दशकं 18 पृथुचरितं जातस्य ध्रुवकुल एव तुङ्गकीर्तेरङ्गस्य व्यजनिसुतः सवेन नाम यद्दोषव्यधितमतिसराजवर्यः त्वत्पादे निहितमना वनं गदोऽभूत् पापो विक्षितितलपालनाय वेनः पौराद्यैरुपनिहित कठोरवीर्य सर्वेभ्यो निजबलमेव सम्प्रशंसन् भूचक्रे तव यजनान्ययं न्यरौल्सीद् सम्प्राप्ते हितकथनाय तापसौघे मत्तोऽन्यो भुवनपतिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शापाग्नौ शलभदशामनायिवेनः तन्नाशात् खलजनभीरुकैर्मुनीन्द्रैः तन्मात्राचिरपरिरक्षिते तदङ्गे त्यक्ताघे परिमथितादधोरुदण्डाद् दोर्दण्डे परिमथिते त्वमाविरासीः विख्यातप्रधुरिधितापसोपदिष्टैः सूताद्यैः परिणुतभाविभूरिवीर्यः वेनार्त्या कबलितसम्पदं धरित्रीम् आक्रान्तां निजधनुषा समाम् अकार्षीः भूयस्तां निजकुलमुख्यवत्सयुक्तैः देवाद्यैः समुचितचारुभाजनेषु अन्नादीन्यभिलषितानि तानि स्वच्छन्दं सुरभितनूमदूदुहस्त्वम् आत्मानं यजति मखैस्त्वयि त्रिधामन् आरब्धे शततमवाजिमेधयागे स्पर्धालु शतमखयेत्य नीचवेषो हृत्वाश्वं तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवरमण्डले जुहूषौ रुन्धाने कमलभवे क्रतो समाप्तौ साक्षात् त्वं मधुरिपुमैषधा स्वयं स्वं तद्दत्तं वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपदः कदापि देव सत्रस्तं मुनिनिवहं हितानि शंसन् ऐक्षिष्ठा सनकमुखान् मुनीन् पुरस्ताद् विज्ञानं सनकमुखोदितं दधानः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तादृक् पृथुवपुरीश सत्वरं मे रोगौघं प्रशमय वातगेहवासिन् श्रीनारायणाखिलगुरो भगवन् नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द हरे श्री पाहि मां पाहि।